धन्वनस्त्वमभयोरार्त्नयोर्ज्यां याश्च ते हस्त इषवः पराता भगवो वप अवदत्यधनस्वदं सहस्राशतेषुतेशीर्षशय्यानां मुखा शिवो नः सुमना भव विज्जं धनः कपर्दिनो विशल्यो बाणवागम्बुता अनेशन्नस्येषव आपुरस्य निषङ्गतिः याते हेतर्मेडश्चमहस्ते बभूवते धनुः तयास्मान् विश्वतत्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधायानादताय कृष्णने उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिते तन्मनो हेतरस्मान् वरुणक्त विश्वतः अतो इति शतस्तवारे अस्मन्निधेहितं नमः शम्भवे च नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय शूरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय